पश्यन्तात्मानवस्थितौ शक्नो प्राकृतात्मानो नैव पश्यन्ति चेतसः कदा विद्वङ्गतं तेजो जगदभासयतेऽखिलो गच्छं गामसि गच्छाग्रो तत्तेजो विद्धिमामगौ गामाविश्वच भूतानि धारयामहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधः सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविजेद चाहो द्वावैवो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि तस्माक्षर उच्यते उत्तमा